श्रीगुरुभ्यो नमः। हरिः ॐ। अथ श्रीमच्चिदम्बरकवचम्। श्रीमच्चिदम्बरमहागुरवे नमः। शिवमुनिरुवाच। अथातः सम्प्रवक्ष्यामि कवचम् श्रीनटेशितुः। सर्वपापप्रशमनम् सर्वापध्वजवारणम्। धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः। ऋजुकायः सुखासीनो भस्मरुद्राक्षमण्डितः। ध्यायन् स्वमानसे भक्त्या पूजयन् श्रीचिदम्बरम्। अङ्गुष्ठादिन्यसेत् सतारममुना विभोः। अस्य श्रीचिदम्बरकवचस्तोत्रमाला महामन्त्रस्य शिवर्षजे नमः शिरसि, त्रिष्टुप्छन्दसे नमः मुखे, श्रीसरस्वती सावित्र्यम्बा समेत श्रीचिदम्बरेश्वराय नमः हृदये। ॐ बीजम्, चिदम्बरः शक्तिः, नमः कीलकम्। श्रीचिदम्बरप्रसादसिद्ध्यर्थे पठने विनियोगः। ॐ ॐ अङ्गुष्ठाभ्याम् नमः। ॐ चिं तर्जनीभ्याम् नमः। ॐ दं मध्यमाभ्याम् नमः। ॐ बं अनामिकाभ्याम् नमः। ॐ रं कनिष्ठिकाभ्याम् नमः। ॐ चिदम्बरं करतलकरपृष्ठाभ्याम् नमः। ॐ ॐ हृदयाय नमः। ॐ चिं शिरसे स्वाहा। ॐ दं शिखायै वषट्। ॐ बं कवचाय हुम्। ॐ रं नेत्रत्रयाय वौषट्। ॐ चिदम्बरम् अस्त्राय फट्। ध्यानम्। ब्रह्मेन्द्रादिमरुद्गणार्चितपदम् भास्वज्जटामण्डितम् भालाक्षम् वरदाभयाङ्कितकरम् शूलादिदिव्यायुधम् भक्तानामभयप्रदम् स्मितमुखम् सद्भूतिपुण्ड्रान्वितम् देवीभ्यामनुसेवितम् हृदि भजे सर्वार्थदम् सादरम्। लं पृथ्वीतत्त्वात्मकम् श्रीचिदम्बरमहागुरवे गन्धम् कल्पयामि नमः। हं आकाशतत्त्वात्मकम् श्रीचिदम्बरमहागुरवे पुष्पम् कल्पयामि नमः। यं वायुतत्त्वात्मकम् श्रीचिदम्बरमहागुरवे धूपम् कल्पयामि नमः। रं तेजस्तत्त्वात्मकम् श्रीचिदम्बरमहागुरवे दीपम् कल्पयामि नमः। वं अमृततत्त्वात्मकम् श्रीचिदम्बरमहागुरवे अमृतनैवेद्यम् कल्पयामि नमः। सं सर्वतत्त्वात्मकम् श्रीचिदम्बरमहागुरवे सर्वोपचारान् राजोपचारान् अनन्तकोटिनमस्कारांश्च कल्पयामि नमः। सर्वत्र माम् पातु चिदम्बरेशो महाभयादार्यकुलावतारः। प्राच्याम् प्रपातु प्रभुरार्यदेवो यमस्य सोऽव्याद्दिशि दिव्यकान्तिः। रुद्रः प्रतीच्याम् वरपाशधारी दिश्युत्तरस्याम् परमेश्वरोऽव्यात्। पायात्कृशानोर्दिशि भालनेत्रो बालेन्दुचूडोऽवतु जातु नश्च। वायव्यभागे वतु माम् पुरारिः पायादुमेशो दिशि माम् हरस्य। ऊर्ध्वप्रदेशे वतु वीरभद्रो माव्यादधस्तात्त्रिमतप्रपूज्यः। जटाधरः पातु सदा शिरो मे पायाल्ललाटम् शिखिमल्ललाटः। नेत्रे ममाव्याद्धरि नेत्रपूज्यो नासाम् ममाव्याद्वरभूसुरेन्द्रः। श्रुत्यन्तदेवश्रणलद्वजं मे पायात्कपोलौ सुकपोलवालः। मम प्रपायाद्वदनं वदान्यः पायान्मदीयां रसनां रसज्ञः। कण्ठं ममोत्कण्ठमनाः प्रपायादं सद्वजं पातु सुहंसकीर्तिः। बाहुध्वजं मेवतु बाहुलेयो हस्तौ ममाव्याद्वरहस्तशूलः। ममाङ्गुलीः पातु धृताक्षमालः पायादुरो मे सुरसिद्धवन्द्यः। कुक्षिं सदा रक्षतु विश्वदक्षो ममावलग्नं शुभलग्नमूर्तिः। नाभिस्थलं मे मृगनाभिगन्धः पृष्ठं ममाव्याद्वृषपृष्ठवासी। कटिं ममाव्यात्करटीन्द्रचर्मा सोऽव्यान्ममोरो नररूपधारी। जानुध्वजं मे नगजानुसारी जङ्घालसङ्घोऽवतु जङ्घके मे। पादध्वजं पातु च पर्वतस्थो मां पूर्वजामेवतु देशिकेशः। द्वितीयजामे दिवसस्य शम्भुः पायात्तृतीये परिपूर्णरूपः। या मे ನಮ್ಮ ಆಧ್ಯಾತ್ಮಿಕ ಸಂಸ್ಕೃತಿ ಯೂಟ್ಯೂಬ್ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ.